शुक्रवारद शुक्रवारदप्रार्थने शुक्रगृहध्यान हिमकुन्दमृणलाभं दैत्यानं परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं श्रीमहालक्ष्मिप्रार्थने नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रागदाहस्ते गदाहस्ते नमोऽस्तु ते वन्दे लक्ष्मीं परशिवमयीं शुद्धजाम्बूनदावां तेजोरूपां कनकवसनां सर्पभूषो ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं ददानाम् आद्यां शक्तिं सकलजननी विष्णुवामाङ्कसंस्थां देवी प्रसीद प्रसीदहरिवल्लभे क्षीरोधामतनोद्भूते तुलसी त्वां नमाम्यहं यन्मूले सर्वतीर्थानि यन्मध्ये सर्वदेवता यदग्रे सर्ववेदाश्च तुलसी त्वां नमाम्यहम् श्रीराजराजेश्वरीस्तोत्रं कल्याणी करुणार सार्धहृदया कल्याणसन्धायिनी मंत्रलक्ष समन्विते, मोहनाशिनी कामेशाङ्काविलासिनी कलौगीरामावासा भूमिः शिवा श्रीचक्रादिनिवासिनी विजयते श्रीराजराजेश्वरी अम्बाशाम्भवी चन्द्रमौळीरबला अपर्णा उमा पार्वती काली हैमावती शिवारुत्रीनयनी, कात्यायनी भैरवी चिद्रूपी परदेवता भगवती श्रीराजराजेश्वरी कदम्बवनचारिणी मुनिकदम्बकादम्बिनी नितम्बचितभूधरां सुरनितम्बिनी सेविता नवाम्बुरलोचनाम् अभिनवाम्बुदश्यामलां त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरिमाश्रये सिन्दूरारुणाविग्रहां त्रिनयनां माणिक्यमौलिस्पुरतारानायकशेखरां स्मितमुतिमापीना वक्षोरुहाम् पाणिव्यामणि पूर्णरत्नं जशकं रक्तोत्पलं बिभ्रती सौम्यां रक्तघटस्थरक्तचरणां ध्यायेत् परमाम्बिकम्